नमस्ते। एका कथा। एकदा नारदः वैकुण्ठं गच्छति। तत्र महाविष्णुं पृच्छति, नामस्मरणेन श्रवणेन वा किं भवति इति। तदा महाविष्णुः नारदं प्रति यत्किमपि जीविनम् उद्दिश्य नामं वदतु इति वदति। तदा नारदः भूलोकम् आगत्य एका मक्षिका समीपे नारायण नारायण इति वदति। नामश्रवणेन मक्षिका मरिष्यति। तेन भीतः नारदः वैकुण्ठं गत्वा सर्वं व्यवहरति। पुनः महाविष्णुः नारदं नामं वक्तुं प्रेषयति। इदानीं नारदः एक पतङ्गसमीपे नारायण नारायण इति वदति। पतङ्गोऽपि मरिष्यति। पुनः विष्णुसमीपे गत्वा सर्वं नारदः व्यवहरति। पुनः विष्णुः नारदं भूमौ प्रेषयति। इदानीं नारदः एकः हरिणः समीपे गत्वा नारायण नारायण इति वदति। हरिणोऽपि मरिष्यति। तदा चिन्तितः नारदः एकः वत्सः समीपे गत्वा गोवत्स समीपे गत्वा नारायण नारायण इति वदति। वत्सः अपि मरिष्यति। तेन चिन्तितः ग्रस्तः नारदः पुनः वैकुण्ठं गत्वा सर्वं व्यवहरति। पुनः महाविष्णुः नारदं भूमौ प्रेषयित्वा नामं वक्तुम् आज्ञापयति। इदानीं चिन्तितः व्यस्तः नारदः सर्वत्र अटनं कृत्वा एका राजसभायाम् आगच्छति। तत्र उत्सवसमारब्धः अस्ति। नारदं दृष्ट्वा सर्वेपि प्रीताः भवन्ति। यतोपि तत्र सद्य एव राजकुमारः प्रसूतः। देवर्षिः राजकुमारम् आशीर्वादितुम् आगतः इति सर्वे चिन्तितः। राज्ञापि मनसि महान् सन्तोषः जातः। सः सद्यजातशिशुं नारदं दत्त्वा आशीर्वादम् इच्छितुं प्रार्थयति। तदा नारदः नारायण नारायण इति वदति। नामश्रवणेन सद्यशिशुः सद्य एव ज्ञानी बालकः भवति। भूत्वा नारदं नमस्कृत्य तस्य पूर्ववृत्तान्तं व्यवहरति। पूर्वं यदा मया मक्षिकारूपे जातं तदा भवद्भिः नारायणश्रवणेन मम जीवनस्य परिवर्तनं जातं। तदारभ्य पतङ्गजन्म, हरिणजन्म, गोवत्सजन्म, इदानीं दुर्लभमनुष्यजन्मं मया प्राप्तम् इति मया प्राप्तः इति सः कुमारः वदति। एतेन तत्रत्य सर्वे जनाः विस्मिताः भवन्ति। नारदोऽपि तस्य प्रश्नस्य नामश्रवणेन किं भवति इत्यस्य उत्तरं स्वीकृत्य मनसि महाविष्णुं नमति। ओम।